मुनित्रय प्रार्थना येनाक्षर समाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ओम नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्या संप्रदाय प्रवर्तकेभ्यो मुनिभ्यो महद्भ्यो गुरुभ्यः। अस्यां कक्षायां द्वित्वप्रकरणं प्रारभ्यते। वित् षट्चत्वारिंशत्तमसूत्रम् 8446 अचो रहाभ्यां द्वे। पूर्वसूत्रात् यरो अनुनासिके अनुनासिको वा इति सूत्रात् यरः इति अनुवर्तते। यरः द्वे भवतः। कस्य यरः? अचो रहाभ्याम्। अचः इति पंचमी एकवचनम्। अचः उत्तरौ इत्यर्थः। रहाभ्याम् अचः उत्तरौ यौ रेफ अकारौ ताभ्याम् रहाभ्याम् इति पुनः पंचमी द्विवचनम्। ताभ्याम् उत्तरस्य यरः द्वे भवतः। अचः उत्तरौ यौ रेफ हकारौ ताभ्याम् उत्तरस्य यरः द्वे भवतः इति सूत्रार्थः। उदाहरणं प्रथमम् अर्च पूजायाम् इति धातुः। तस्मात् घञ् प्रत्ययः। अर्च प्लस घञ् इति स्थिते चयोः कु घिण्यतोः इति 7352 सूत्रात् चकारस्य ककारः अर्क इति भवति। अत्र अर्क इत्यस्मिन् अकारात् परो रेफः वर्तते। रेफात् परः ककारः यर् वर्तते। तस्य यरः ककारस्य द्वित्वं भवति। अर्कः इति ककार द्वित्वं भवति। अत्र ए सेकंड एग्जांपल मर्च शब्दार्थः इति धातुः। चुरादि धातुः मर्चयति मर्चयते इति। अत्र अस्मात् धातोः इण भी का पा शल्यति मर्चिभ्यः कन् इति उणादि सूत्रेण कन् प्रत्ययः। अत्र कन् इत्यस्य नकारः इत् क इति शिष्यते। मर्च धातोः मर्च प्लस क इति स्थिते चोः कुः 8230 सूत्रेण चकारस्य ककारः मर्क मर्क प्लस क मर्कः इति रूपं भवति। अत्र ककारद्वयं वर्तते मर्कः इति। अचः परः रेफात् मर्क ककारस्य द्वित्वं मर्कः इति। अनदर एग्जांपल ब्रह्मा ब्रह्मा। अत्रापि ब्र इति अनन्तरस्य अकारस्य परस्य हकारः तस्मात् परः मकारः यर् तस्य द्वित्वं। सो मकारस्य द्वित्वे कृते ब्रह्मा इति रूपं भवति। अत्र मकारद्वयम्। अत्र एवं भवति उच्चारणे एको मकारो वा मकारद्वयं वा
उच्चारणं कर्तुम् उच्चारण भेदं दर्शयितुं किञ्चित् कष्टतरं भवति तथापि लेखन समये तत्र कष्टं न भवति अनदर एग्जांपल कुनु इति धातुः कुनु अपनयने नुते इति लट् रूपम् अपपूर्वक हनु धातोः लट् लकारे प्रथम पुरुष एकवचने अपहनुते इति रूपम् अत्र अप इत्यस्य अन्ते अकारः वर्तते अकारात् परे हकारः वर्तते हकारात् परः नकारः वर्तते तद् नकारः प्रस्तुत यर् तस्य द्वित्वे कृते अपहनुते इति नकारद्वयम् अत्र दृश्यते देन् अचः इति किमर्थम् उक्तं तस्य प्रयोजनं किम् यदि हकारो वा रेपो वा अचः परस्य यदि न भवति एतत् कार्यम् अत्र न भवति द्वित्वम् जरः द्वित्वं भवति न भवति इत्यर्थः इति दर्शनीयम् उदाहरणं कुनुते अत्र कुनुते इति धातु लट् रूपं नु धातोः अत्र अकारपूर्वः नास्ति हकारः सो अकारः पूर्वः नास्ति इति कृत्वा नकारस्य द्वित्वं न भवति A second example of that is mala sanchalane iti dhatuh tasmat hetumati nichi mala plus nichi mitam hrasvaha iti 6492 sutrena atra kim malayati iti rupam bhavati kim malayati iti vakye atra makara purvah akarah vartate अचः पूर्वस्य हकारः अत्र नास्ति इति कृत्वा मकारस्य द्वित्वं न भवति now we will go to the next सूत्र अनचिच अचः यरः इति पूर्व सूत्रात् अनुवर्तते वा इत्यपि 45 सूत्रात् वा इत्यपि यरो अनुनासिके अनुनासिको वा इति तस्मात् वा इति अनुवर्तते तो अनचिच अत्र अचः यरः इति वर्तते यरः अचः प्रथमम् अचः इति पंचमी एकवचनम् अचः उत्तरस्य इत्यर्थः यरः एतद् षष्ठी एकवचनम् यरः द्वित्वं भवति यरः द्वित्वं भवति द्वे अपि अद्वर्तते अत्र अनचि इति तत्र एकः कंडीशन वर्तते यर् अनन्तरम् अच् न भवेत् इति तो अचः उत्तरस्य यरः द्वे वा भवतः अनचि परतः so it is to be remembered here there should be one ach and after the words yer should be there and after yer there should not be ach in that case yarah dve bhavatah dve va bhavatah vikalpena bhavatah so we will go to the examples are to be examined very closely dadhi plus अत्र अत्र यणादेशः करणीयः इकारस्य यकारादेशः दध्यत्र if we analyze the letters in that दकारः अकारः धकारः यकारः अत्र here the second letter is akarah the third letter is dhakarah so achah parasya yar vartate atra dhakarasya yarah anantaram achna vartate yakarah vartate so this is a suitable example for our kriya the kriya is dhakarasya dvitvam so it becomes dadyatra dhakarasya
द्वित्वं भवति. Again, when dhakarasya dvitvam is done, jalam jas jasi iti sutrena 8453 coming vachyamana sutrena prathama dhakarasya dakaraha bhavati. So the first dhakara will get converted into dakara. So dadyatra iti ekam rupam. Yadi atra dvitvam yadi na bhavet dadyatra. So here the difference is dhakarasya dvitvam अथवा द्वित्वराहित्यम तदेव अत्र भेदः. दध्यत्र दध्यत्र. As I said before, there is no there is resemblance in pronunciation. There doesn't appear to be any difference in pronunciation, but still in script you can get that dvitvam. Dadyatra, that is the first rupam is Dakaradanantaram Dhakaraha, Anantaram Yakaraha. The second rupam is Dhakaradanantaram Yakaraha. In the same way, the second example, Madhu plus Atra. Atrapi, we will just divide the letters. Ma, Dh, V, Atra. Atra, Makarat param Akaraha vartate. Tasmat param yar vartate. Tasmat param achina vartate vakaraha vartate. Al vartate. So this is a suitable example for our Dvitva of Dhakara. So when the Dvitva of Dhakara is done, Mad Dh Vatra iti stite, again Jalam jas jasi iti prathama Dhakarasya Dhakaraha. Madhuvatra iti ekam rupam. Pache द्वित्वं यदि न भवति धकारस्य मध्वत्र. एतदपि अचः इत्येव. अचः अनन्तरस्य यरः एव. So the counter example will be स्मि इति धातुः. स्मि ईषद् हसने. स्मि तस्मात् तप्रत्ययः. अत्र स्मिता इत्यत्र सकारस्य सकारात् पूर्वम् अच् नास्ति. सकारात् पूर्वम् अच् नास्ति. So dhatu is starting with sakara. So here because अच् नास्ति इति कृत्वा अत्र सकारस्य द्वित्वं न भवति. एवमेव धुमा धातुः. धुमा ध्वनि शब्दाग्नयोः. धुमा तस्मात् तप्रत्ययः. अत्रापि the dhatu contains dhakara as the first letter. tat purvam ach nasti iti tena dhakarasya dvitvam na bhavati. Tumatam iti rupam bhavati. Now there are three vartikas here, very important. The first vartikam states yanaha mayaha dve bhavataha iti vaktavyam. I have made the sandhi vibhaga here. Yano mayo dve bhavataha iti vaktavyam. If you make the sandhi vibhaga, yanaha mayaha dve bhavataha iti vaktavyam. Atra yanaha and mayaha. The first one, if you take it as Panchami, yanaha uttarasya iti artho bhavati. The second one, mayaha, iti, if you take it as sasti, maya ityasya dvitvam iti artho bhavati. So here, if you take yanaha as panchami ekavachanam and mayaha as sasti ekavachanam, the example, suitable example will be ulka ityasya shabdasya. Ulka, atra u iti Ache.
लकारः वर्तते अनन्तरं लकारः यण् तस्मात् परस्य मय मय प्रत्याहारे ककारः. So here लकार उत्तर लकाराद् उत्तरस्य ककारः तस्य द्वित्वं करणीयं भवति. उल्का इति उल्का ककारद्वयम् अत्र. Another example, वाल्मीकि वाल्मीकः और वाल्मीकिः. अत्र Valmika will take. Valmika means the lakara is there. Yana. Yanaha uttarasya makaraha. Etad maya. So yanaha uttarasya makarasya dvitvam krute dvitve krute Valmikaha iti makarasya dvitvam makaradvayam atra bhavati. अपरे केचन एवं व्याख्यानं कुर्वन्ति यणः इति षष्ठी करोतु मयः इति पंचमी करोतु. तेन किं भवति? मयः उत्तरस्य यणः द्वित्वं भवति इति अर्थो भवति. अत्र उदाहरणम् एवं भवति. दध्यत्र इत्यत्र धकारः मय मयः उत्तरस्य यकारः यण् तस्य यण् यकारस्य द्वित्वं कृतं चेत् दध्यत्र इति रूपं भवति. अत्रापि you don't get the difference in pronunciation, but in writing you have to write dhakara yakara and again yakara. Yanah dvitvam atra. एवमेव मध्वत्र इत्यत्र वकारस्य द्वित्वं मध्वत्र. Now another Vartikam says शरः खयः द्वे भवतः इति वक्तव्यम्. अत्रापि शरः खयः इति स्थिते वार्तिके शरः इति पंचमी एकवचनं कृतं खयः इति षष्ठी एकवचनं कृतं. एवं चेत् एवं भवति. उदाहरणं स्थाली. अत्र सकारः थकारः आकारः लकारः ईकारः. अत्र सकारस्य उत्तरस्य थकारः. सकार इज इन शर. शरः उत्तरस्य शरः सकारात् उत्तरस्य अत्र खय थकारः. So here शरः उत्तरस्य खयः द्वे भवतः इति उक्तं चेत् अत्र थकारस्य द्वित्वं भवति. So स्थाली इति एतत् थकारस्य द्वित्वम्. Again here जरो जरि सवर्णे इति वक्ष्यमाण सूत्रेण 64 सूत्रेण प्रथम झरः लोपः. So थकारस्य लोपः प्रथम थकारस्य लोपः स्थाली इति रूपं भवति. Now another example of the same शरः उत्तरस्य खरः द्वित्वम्. Another example स्था इति धातुः गतिनिवृत्तयोः गतिनिवृत्तौ इति. तस्मात् तृचि प्रत्ययः स्थातृ तस्य प्रथमा एकवचनं स्थाता. अत्र सन्निवेशः कथं भवति? अक्षराणां सन्निवेशः सकाराद् उत्तरस्य थकारः भवति अत्र. So सकारः इन शर शरः उत्तरस्य मय खयः थकारः खय. तो सकाराद् उत्तरस्य शकारस्य द्वित्वं करणीयं भवति. If you take खयः इति पंच षष्ठी, तो थकारस्य द्वित्वे कृते स्थाता इति रूपं भवति. Again खरिच इति वक्ष्यमाण सूत्रेण प्रथम थकारस्य थकारः 8454 सूत्रेण. So प्रथम थकारस्य थकारे कृते स्थाता इति रूपं भवति.
So this is the second example. Now we will take the example Sharrityasya Dvitvam. Sharrityasya Dvitvam. Khaya iti Panchami. Khaya uttarasya Sharaha. That example we will take here. Vatsaha. Vatsaha means a calf or a small child. Vatsaha. Ata Sharaha iti Sasti. Khayaha iti Panchami. Evam Svikriyate. So here Takarat Parasya Sakaraha. Takara is in Khaya. Tasmat Parasya Shar Sakaraha. So Sakarasya Dvirvachanam Karaniyam. So Vatsaha iti Rupam Bhavati. Sakaradvayam. Another example of the same situation, Sharaha iti Sasti, Khayaha iti Panchami. That example will be Ichuhu. Ichuhu means atra Shakaraha. Kakara Shakara Samyukta Aksharaha. Atra Kakaraha Khai. Khayaha Uttarasya Shakaraha. Shar. So Sharaha Dvitvam Karaniyam. So Sakarasya Dvitvam. Thereby Ikshuhu iti Sakarasya Dvitvam Bhavati. Then another example of the same type, Kshiram. Atra Shakaraha. Kakara Shakara Samyukta Aksharaha. Atra Kakarat Anantaram Shakaraha Vartate. That means Khayaha Anantaram Shar. Sharaha Dvitvam Karaniyam. So Atra Kshiram iti Sakaradvayam Bhavati. Another example, Apsaraha. Apsaraha means Devanam Vesya. Atra Pakarat Anantaram Sakaraha Vartate. Khayaha Uttarasya Shar. Sharaha Dvitvam Krutam Chet. Atra Apsaraha iti Sakaradvayam Bhavati. And another Vartikam is also equally important. Avasane cha yaro dve va bhavataha iti vaktavyam. Avasane. Avasane nama padasya avasane. Avasane cha yaraha dve va bhavataha. Padasya ante yadi yar vartate tasya dvitvam va bhavati. Udaharanam Vak iti shabdi padam. Etat padam vachi iti dhatoho vacha paribhashane iti dhatoho viprachayantaha dirgho asamprasaranancha iti unadi 2.67 sutram. Tena vachi dhatoho vak iti rupam bhavati. Etad padam bhavati. Vak iti tasmat su bhavati chet su ityasya लोपेन वाक् इति भवति. अत्र वाक् इति पदं भवति. पदस्य अवसाने ककारः वर्तते. तस्य द्वित्वं विकल्पेन भवति. तो वाक् अत्र ककारद्वयम् अथवा द्वित्वं नास्ति चेत् वाक्. एवमेव अनदर एग्जांपल त्वचि. त्वचि चोः कुहु इति त्वक् भवति. त्वक् मीन्स चर्म, स्किन. त्वक् अत्र पदस्य अवसाने ककारः वर्तते, यर् वर्तते. तस्य द्वित्वे कृते त्वक् इति ककारद्वयं, पक्षे एकमेव ककारः त्वक्. अनदर एग्जांपल, इंटरेस्टिंग एग्जांपल, षष् इति नित्य बहुवचनान्त शब्दः. सकार सकार अंत शब्दः. सिक्स् इत्यर्थः.
तत्र प्रथमा बहुवचने षष् प्लस जस् इति स्थिते षड्भ्यो लुक् इति जस् इत्यस्य लुक् भवति. सो the padam will be षष्. पदस्य अन्ते जस्त्वं सकारस्य डकारः वा अवसाने इति टकारः. सो षट् इति पदं भवति. पदस्य अवसाने टकारः वर्तते जर्. तस्य द्वित्वे कृते षट् षट् इति भवति. पक्षे षट्. अनदर एग्जांपल तत्. तत् इति सर्वनाम शब्दः, नपुंसकलिंग शब्दः, तकारान्त शब्दः. सो अवसाने तत्र तत् प्लस तत् नपुंसकलिंगे तत् इत्यस्य प्रथमा विभक्ति एकवचन रूपं तदेव. सो अवसाने तकारः वर्तते. अत्र तस्य द्वित्वं कृतं चेत् तत् इति रूपं भवति, अथवा द्वित्वम् अकृतं चेत् तत् इति रूपं भवति. Now we will go to the next sutra. Na आदिन्याक्रोशे पुत्रस्य द्वे. द्वन्द्व विभाग क्रियते. न आदिनि आक्रोशे पुत्रस्य. पुत्र शब्दस्य द्वे भवति इति अर्थः. पुत्र शब्दे तकार रेफौ वर्तते. तत्र तकारस्य द्वित्वं भवति, द्वित्वं न भवति इति निषेधः. कुत्र कस्मिन् सन्दर्भे न न न इति निषेधसूत्रं, न द्वित्वम् इति. आदिनि इति शब्दे परे, आदिनि इति शब्दे यत्र आक्रोशः गम्यमानो भवति. आक्रोशो नाम निंदा, accusation. So here वृत्ति is like this. आदिनि शब्दात् अथवा आदिनि परतः आक्रोशे गम्यमाने पुत्र शब्दस्य न द्वे भवतः. पुत्र शब्दात् परम आदिनि इति शब्दः भवितव्यः. आदिनि मीन्स अद धातोः निनि प्रत्ययान्ते आदिनि इति भवति. आदिनि मीन्स ईटर. पुत्रस्य खादि नाम पुत्रं खादति इत्यर्थः. So this is an accusation. So आक्रोशे गम्यमाने, निंदायां गम्यमाने पुत्र प्लस आदिनि इति स्थिते अत्र पुत्र शब्दे तकार रेफौ वर्तेते. तकारस्य द्वित्वं न भवति. अनचिच इति पूर्वसूत्रात् अत्र अचः परस्य तकारस्य पुनः रेफः वर्तते इति अच् न वर्तते इति कृत्वा अत्र तकारस्य द्वित्वं प्राप्तम् अनचिच इति सूत्रेण. यत्र यद् अनचिच इति सूत्रेण द्वित्वं प्राप्तं तद् द्वित्वम् अत्र न भवति इत्यर्थः. सो पुत्रादिनि त्वमसि पापे इति वाक्यं कृतम्. This vakyam has been done to indicate that is a nindatmaka vakyam. Putradini tvamasi pape. It translates into English, oh, you sinner lady, you are eating your own sons or daughters. So this is an accusation. Why this is accusation is possible means certain lions, the lioness who delivers lion babies, it kills its own sons or daughters. That is a peculiarity of that tribe.
and also certain snakes are also seem to be eating their own eggs. So in that occasion, accusation takes place. So when accusation takes place, nindayam gamyamanayam putra shabdasya takarasya द्वित्वं न भवति पुत्रादिनी इति रूपं भवति आक्रोशे इति किमर्थम् उक्तम् यदि when you are telling a fact when you are not accusing anybody तत्त्वकथने द्वित्वं भवत्येव पुत्रान् अत्ति इति पुत्रादिनी पुत्रादिनी अत्र तकारस्य द्वित्वं भवति तकारस्य पुत्र अत्र तकारद्वयम् and again repa. So पुत्रादिनी इति अत्र द्वित्वं भवति पुत्रादिनी नाम शिशुमारी पुत्रादिनी व्याघ्री you are just telling a fact तत्त्वकथनम you are stating a fact you are not accusing anybody so शिशुमारी व्याघ्री इत्यर्थ अत्र there are certain vartikas which are equally important वार्तिकं 1 तत्परे च इति वक्तव्यम् तत्परे तस्य परे पुत्र शब्दात् पुनः पुत्र शब्दे अपि वक्तव्यम् तत् द्वित्व निषेधः वक्तव्यः इति अत्र उदाहरणं पुत्र पुत्रादिनी त्वमसि पापे अगेन दिस इज एक्यूजेशन अत्र पुत्र शब्दस्य रिपिटिशन हैज बीन डन पुत्र तत्र अपि तकारस्य in both the words putra takarasya dvitvam na bhavati putra putradini tvamas because this is accusation another vartikam va hata jagdha paraha iti vaktavyam hata jagdha paraha adini means killing and eating अत्र हत जग्ध शब्दयोः परतः पुत्रस्य वा निर्वचनं न भवति इति व्याख्यातम् अत्र वा निर्वचनं न भवति इट इक्वल्स टू से निर्वचनं भवति अथवा न भवति उदाहरणं पुत्रहति अत्र पुत्रः हतः अनया इति पुत्रहति शब्दः पुत्रः जग्धः अनया इति पुत्रजग्धी शब्दः बहुव्रीहि समासः अत्र हति हत जग्ध इति आदेशो अस्वाङ्गपूर्वपदात् वा बहुव्रीहेः इति अत्र ग्नीष् प्रत्ययः अदो जग्धिः ल्यप् तिकिति इति सूत्रेण 2436 सूत्रेण अद भक्षणे इत्यस्य ति प्रत्यये परे जग्धि आदेशः किलर ऑफ द सन्स इत्यर्थे सो पुत्र एंड पुत्र इति पूर्वं हत और जग्ध हत जग्ध शब्दयोः परतः पुत्रस्य वा द्विर्वचनं तो द्विर्वचनं विकल्पेन भवति इति अत्रापि पुत्र हति अत्र द्विर्वचनं पुत्र हति इति अत्र द्विर्वचनं न कृतं चेत् पुत्र हति एवमेव पुत्र जग्धि एवं अनदर वार्तिकं चयो द्वितीयाः शरि पौष्करसादेः पौष्करसादी is the name of a grammarian before Panini so tasya matena चयः द्वितीयाः भवन्ति शरि परतः पौष्करसादेः आचार्यस्य मतेन चयः द्वितीयः भवति शरि परतः अत्र चयः मीन्स का च टा ता प
These are all in chaya pratyahara. Chayah, any letter in chaya pratyahara, tasya dvitiyah bhavati. So chakarasya chakaro va, takarasya thakaro va, थकारस्य ठकारो वा एवं द्वितीयाक्षरं भवति शरि परतः. We will take up examples. थकारस्य थकारादेशः. थकारा belongs to char. द्वितीयाक्षरं थकारः अत्र. So वत्स इति थकारात् सकारः. अत्र थकारस्य थकारादेशे कृते वत्सः इति पक्षे भवति. पक्षान्तरे वत्सः. प्रथम रूपे तकारः, द्वितीय रूपे द्वितीयाक्षरं थकारः. Another example, क्षीरम् इत्यत्र ककारात् परं सकारः वर्तते. सकारः शर्. शरि परे ककारस्तु द्वितीयाक्षरं विकल्पेन. सो खकारः. सो ककारस्य खकारे कृते क्षीरम् इति एकं रूपम् अथवा क्षीरमिति. अत्र ककारो वा खकारो वा अत्र आदेशो भवति इति. Another third example is अप्सराः इत्यत्र पकारादनन्तरं सकारः वर्तते. पकारः चै मध्ये वर्तते, सकारः शर् मध्ये वर्तते. सो चयः द्वितीया भवति शरि परे. सो पकारस्य द्वितीया फकारः. सो अप्सराः इति रूपं भवति विकल्पेन. Now we'll go to the next सूत्रम. 8449. शरो अचि न इति निषेधः अनुवर्तते द्वे इत्यपि. शरो अचि, शरः अचि परतः. शरः इति षष्ठी एकवचनम्. शर means it's a pratyahara. Sha, sa, sa. Achi parataha sharaha na dve bhavataha. Dvitvasya nishedhaha. Atra dvitvasya nishedhaha किमर्थं कृतम्? अचोरहाभ्यां द्वे. अचोरहाभ्यां द्वे इति प्राप्तस्य द्वित्वस्य प्रतिषेधः एतेन सूत्रेण. उदाहरणम् उच्यते कृश विलेखने इति धातुः. विलेखनं नाम टिल्लिंग द लैंड. तस्मात् लट् प्रथम पुरुष एकवचनं. कृष प्लस स्यप् प्लस तिप् गुणः. कृ ऋकारस्य गुणः कर् भवति. कर्षति. अत्र कर्षति इत्यत्र अकारात् परं रेफः, रेफात् परं शर्. अत्र रेफपरस्य सकारस्य द्वित्वं न भवति. Another example, वृष सेचने. सेचनं नाम रैनिंग. अत्र वृष प्लस शप् प्लस तिप् इति स्थिते लट् लकारे प्रथम पुरुषे एकवचने गुणः लघूपद गुणः वर्षति. अत्रापि अकारात् परं रेफः वर्तते, रेफात् परं शर् वर्तते सकारः. सो सकारस्य द्वित्वं प्राप्तम् अचोरहाभ्यां द्वे इति. अत्र निषेधः कृतः. सकारस्य द्वित्वं न भवति, वर्षति इति रूपं भवति. अनदर एग्जांपल आकर्षः. आंग पूर्वक कृष धातोः कञ् प्रत्यये आकर्ष, अच् प्रत्यये आकर्षः इति रूपं भवति. अत्रापि अकारात् परं रेफः, रेफात् परं शर्, शर् इत्यस्य द्वित्वं, द्वित्वस्य निषेधः आकर्षः. Another example, अच्छदर्शः.
अक्षदर्शः इत्यत्र दृश् धातोः अच् प्रत्ययः दर्श इति भवति। अत्रापि अकारात् परं रेफः, रेफात् परं शर्, शर् इत्यस्य द्वित्वं, द्वित्वस्य निषेधः अक्षदर्शः। देन् अचि इति किम्? यदि शरो अचि इत्युक्तं, शरः उत्तरम् अचि भवति चेदेव द्वित्वनिषेधः। अचि न भवति, अत्र हल्लेव भवति चेत् द्वित्वस्य निषेधः नास्ति। उदाहरणं दृश्यि, तस्मात् निच्, अत्र लघूपधगुणः दर्श् भवति। तस्मात् सार्वधातुके यक् इति यक् प्रत्ययः एतद् कर्मणि भावे आत्मनेपदं ते। सो दर्श प्लसु या प्लसु ते इति स्थिते अत्र रेफात् शकारः, शकारादनन्तरं यकारः, शकारादनन्तरम् अचि न भवति चेत् अचि न भवति इति कारणात् अत्र यः शकारः तस्य द्वित्वं भवति एव। दर्श्यति, दर्श्यते इति रूपं, तत्र द्वित्वं भवति। बिकास् शरो अचि, अचि पर शरः अनन्तरम् अचि नास्ति, हल् अस्ति इति कृत्वा। नौ अनदर नेक्स्ट सूत्रं 50 त्रिप्रभृतिषु शाकटायनस्य न द्वे, द्वित्वस्य निषेधसूत्रम्। त्रिप्रभृतिषु, त्रि मीन्स् लेटर्स्, वर्णेषु संयुक्तेषु इत्यर्थः। शाकटायनस्य, शाकटायनः इति एतद् नाम बहुत्र आगतं पाणिनि अष्टाध्याय्याम्। एषः कश्चन व्याकरणवेत्ता पाणिनेः पूर्वः। सो शाकटायनाचार्यस्य मतेन त्रिप्रभृतिषु वर्णेषु संयुक्तेषु द्वित्वं न भवति। त्रिप्रभृतिषु मीन्स् मोर, 3 or more. यदि संयुक्ताक्षरं कंटेन्स 3 or more, then द्वित्वस्य निषेधः। उदाहरणम् इन्द्रः, इन्द्रः इति शब्दे नकारः दकारः रेफः त्रिषु वर्णेषु संयुक्तः। तो अत्र द्वित्वं न भवति। नकार दकार रेफानां संयुक्त वर्णः अनचिच इति नकारस्य द्वित्वं प्राप्तं, तद् निषिध्यते। अत्र चन्द्रः, अत्रापि नकारस्य द्वित्वं प्राप्तं अनचिच इति सूत्रेण अत्र निषेधः। चन्द्रः, अत्र नकार दकार रेफः। चन्द्रः मीन्स् मून्, इन्द्रः मीन्स् स्वर्गाधिपतिः। उष्ट्रः, अत्र षकार टकार रेफानां संयुक्ताक्षरम्। अत्र उष्ट्रः इति अनचिच इति अत्र द्वित्वं प्राप्तं, तद् निषिध्यते। अत्र राष्ट्रं, राष्ट्रं न, उष्ट्रः नाम कैमेल्, राष्ट्रं नाम प्रजा। राष्ट्रम् इत्यस्यापि द्वित्वस्य निषेधः। सकार टकार रेफ त्रयाणां वर्णानां संयुक्ताक्षरम्। अत्र भ्राष्ट्रम्, अत्रापि त्रयाणां वर्णानां संयुक्ताक्षरम्, अत्र द्वित्वं न भवति। सो दिस् इस् त्रिप्रभृतिषु शाकटायनस्य, शाकटायनाचार्यस्य मतेन त्रिप्रभृतिषु वर्णसंयुक्तेषु द्वित्वं न भवति इति। The second, another sutram here, 51st, that also the opinion of a particular Vyakarana Veta before Panini. Sarvatra Shakalyasya Nadve iti anuvartate. Shakalyaha Shakalyacharyasya Matena Sarvatra Dvirvachanam Nabhavati.
सर्वत्र मीन्स त्रिप्रभूतिषु वा द्विप्रभूतिषु वा सर्वत्र. नाम this sutram is for the sake of when three prabhuti nasti, when three letters are not there, only two letters are there, even then atra dvitvam na bhavati iti uktam Shakalyaacharya matena. उदाहरणं पूर्वम् उक्तम् अर्कः इति ककारद्वयम् उक्तं पूर्वम्. एषः शाकल्य आचार्यस्य मतेन अत्र द्वित्वं न भवति. अर्कः इत्येव एकं ककार एव वर्तते. मर्कः इति पूर्वसूत्रे अत्र अचोरः भ्यां द्वे इति सूत्रे अत्र ककारस्य द्वित्वम् उक्तं. किन्तु शाकल्यास आचार्यस्य मतेन ककारस्य द्वित्वं न भवति, मर्कः इति. ब्रह्मा इत्यत्रापि अचोरः भ्यां द्वे इति द्वित्वम् उक्तं पूर्वसूत्रे, अत्र न भवति इति शाकल्याचार्यस्य मतं. ब्रह्मा अपह्नुते एतदपि उक्तं पूर्वं सूत्रे. नकारस्य द्वित्वं भवति इति, द्वित्वं न भवति इति शाकल्याचार्यस्य मतं. Then another sutram 8452 दीर्घाद आचार्याणाम. एतदपि निषेध सूत्रम, द्वित्वस्य निषेधः. आचार्याणाम, आचार्याणाम मतेना, that means सर्वेषाम् आचार्याणाम मतेना. All the grammarians they unanimously agree. Nitya, when the sutram is nityam, दीर्घात् दीर्घाक्षरात् उत्तरस्य आचार्याणां मतेन द्वित्वं न भवति. दीर्घाक्षरात् उत्तरस्य द्वित्वं न भवति. फॉर एग्जांपल दात्रम् इति शब्दः दाप् लवने इति धातुः दाति इति रूपं, तस्मात् स्ट्रन् प्रत्ययः दात्र, दात्रम् इति नपुंसकलिङ्गः, सिकिल etc are called datram. So atra da iti dirghaksharam, tasmad anantarasya takara repau, atra dvitvam na bhavati. अत्र आचार्य एतत् आरंभ सामर्थ्यादेव तस्य सिद्धिर्भवति, किन्तु आचार्य ग्रहणं पूजार्थं. सर्वेषु यत्र दात्रम् इत्यस्य अनचिच इति प्राप्तस्य प्रतिषेधः. एवं पात्रम् इति शब्दः पाने इति धातोः स्ट्रन् प्रत्ययः पीयते अनेन इति अर्थे पात्रं. पात्रं मीन्स a small vessel by which water is drunk. So अत्रापि पा इति दीर्घाक्षरं वर्तते इति कृत्वा अत्र त्र इत्यस्य द्वित्वं न भवति. एवं मूत्रं, मूत्रं मीन्स यूरिन्, तत्रापि मू इति दीर्घाक्षरं वर्तते इति त्र इत्यस्य द्वित्वं न भवति. सूत्रं, सूत्रमिति अत्र सूत्र इति धातोः अतिप्रत्ययः. Sutra means a thread, or in Vyakarna Shastra, a rule is called Sutram. So, atrapi su iti dirgha acharam vartate iti tra ityasya dvitvam na bhavati. Sarve sudaharaneshu anachicha iti praptasya pradishedha. Now, we will go to the next Sutram, 8453. Jalam jas jashi. The pronunciation of the sutra should be done very correctly. Otherwise, there is a possibility of misconstruing. Jhalam, atra jhakara, cha cha ja ja. Second word is jas, atra ja, alpa prana. Jhashi, atra jhakara, cha cha ja ja. Fourth letter. Here, these three are प्रत्याहारास. झल प्रत्याहारे किं भवन्ति, कानि अक्षराणि भवन्ति,
chakaraad arabhya anta paryantam. So removing ya, ra, la, va, these are upasthas, and then removing the anunasikas, all the rest of the hulls, rest of the consonants are included in jal pratyahara. Jas, jasiti, ja, ba, ga, da, da. All these 5 letters are included in jas. Jasi, jasi ityasya chakaradharabhya jabagada dash paryantam. Ama ja, ba, ga, da, da, ja, ba, ga, da, da. These 10 letters are included in jas. Now here in the sutra, jalam, jash, jashi. Jalam iti atra षष्ठी षष्ठी स्थाने योगा इति परिभाषया तस्य स्थाने आदेशः इति जलां स्थाने आदेशो भवति. कः आदेशः? जलाम् इति षष्ठी बहुवचनं, जस् इति प्रथमा एकवचनं. तो प्रथमा एकवचने यत् स्थितम् अस्ति तद् आदेशः भवति. जलाम् इति स्थानि, अत्र जल स्थानि जस् आदेशः. जलाम जस् भवति. जसि परे is important. Jash means ja, ba, ga, da, da, ja, ba, ga, da, da. So all these are included in jasi. So jalam sthane jash adesho bhavati jasi parataha iti atra sutrasya arthaha. This is very meditatively this is to be remembered. Jalam jas jasi iti. Jalam sthane jasadesho bhavati jasi parataha. Atra udaharaneshu the description, the letters should be identified clearly so that whether it is jal or whether it is jas or jas. Udaharanam uchyate labha dhatu. Labha praptau iti dhatu आत्मनेपदी तस्मात् लुट् लकारः अनद्यतन भविष्यत् कालः प्रथम पुरुष एकवचनं लब् प्लस तास् प्लस डा लुटः प्रथमस्य डारौरसः इति शतासी लुल्लुटोः इति तास् इति प्रत्ययः तस्मात् डा प्रथम पुरुष एकवचनं लब् प्लस तास् प्लस डा इति स्थिते अत्र डा इत्यत्र डित्वात् टेर् लोपः, तास् इत्यस्य टेर् लोपः. सो आस् इति तस्य लोपः भवति. तकारः शिष्यते. तकारः प्लस डा अत्र आ शिष्यते. ता इति रूपं भवति. सो लब् प्लस ता इति भवति. अत्र भकारः झष्. सो झषस्तधोर्धः अधः इति सूत्रेण 8 to 40 सूत्रेण अत्र झषनन्तरस्य तकारस्य धकारादेशो भवति. सो इट बिकम्स लब् प्लस धा. अत्र अत्र अस्माकं सूत्रस्य प्रयोगः भवति. अत्र लब् प्लस धा इति स्थिते लब् इति भकारः जल, धा इति धकारः झस्. तो अत्र कार्यं किं? जलां जस् आदेशः. सो भकारस्य बकारादेशो भवति. भकारस्य बकारादेशः यस्. सो लब् धा इति रूपं भवति. लब् धा. सो दिस इज द रिजल्टेंट ऑफ जलां जस् जसि. एवमेव लब् धातोः तव्य प्रत्ययः लब्धव्यम्. अत्र सर्वमपि भवति. यतस्तधोर्धः इति भवति. अनन्तरं झलां जस् झसि इति भवति. लब्धव्यम् रूपं भवति.
लभ धातोः तुमुन् प्रत्ययः लब्धुम् इति अत्रापि जसस्ततोर्धा जलां जस् झसि इति सूत्रद्वयस्य प्रयोगः. देन् अनदर धातु दुह प्रपूरणे इति धातु. प्रपूरणं नाम मिल्किंग दि एनिमल. तद् अदादिगणः उभयपदी दोग्धि दुग्धे इति रूपद्वयं भवति. अस्यापि लुट् प्रथम पुरुष एकवचन दुः प्लस् तास् प्लस् डा इति स्थिते अत्र दित्वात् टेर् लोपः गुणः लघूपद गुणः. So this becomes दोः दोः प्लस् ता. अत्र दादेर् धातोर् गः इति सूत्रेण 8 to 32 दादेर् धातोर् गः झलि अन्ते च इति सूत्रेण दुः इत्यस्य अकारस्य गकारादेशो भवति. When you make it gakara, then it becomes jas. Jasastador dhaha adhaha iti 8 to 40 सूत्रेण अत्र तकारस्य धा इत्यत्र तकारस्य धकारादेशो भवति. So this becomes dog dha. अत्र अस्माकं प्रकुटसूत्रस्य प्रयोग. दोघ अत्र घकारः वर्तते तद् झल्. नेक्स्ट धकारः वर्तते तद् झस्. सो झलां झस् भवति. धकारस्य दकारादेशो भवति. सो अत्र दोग्धा इति रूपं भवति. दोग्धा मीन्स द पर्सन हू मिल्क्स इत्यर्थः. दोग्धा गोपालनन्दनः सर्वोपनिषदो गावः दोग्धा गोपालनन्दनः इति भगवद्गीता पीठिकायाम् एकः श्लोकः. तत्र दोग्धा इति प्रयोगः. तुमुन् प्रत्यये परे एवमेव हकारस्य घकारः तकारस्य धकारः जलां जस् धकारस्य अत्र घकारस्य जस्त्वं गकारः. दोग्धुम् इति रूपं भवति. दोग्धुम् मीन्स् टू मिल्क. दुः धातोः तव्य प्रत्ययः अत्रापि हकारस्य घकारः गुणः. देन् तकारस्य धकारः घकारस्य जस्त्वं दोग्धव्यम् इति रूपं भवति. एवं अनदर एग्जांपल दिह उपचये स्मियरिंग इत्यर्थः. देग्धि इति रूपं. तस्यापि लुटि प्रथम पुरुष एकवचन दिह तार् धातोर्घः गुणः देघ प्लस ता तकारस्य धकारः यशस्तदोर्धः इति घकारस्य जस्त्वं देग्धुम् इति देग्धा इति लुट् रूपं. देग्धुम् इति तुमुन् प्रत्यये परे देग्धव्यम् इति तव्यत् प्रत्यये परे. नौ बुध अवगमने वादि धातुः बोधति इति रूपं भवति. तस्मात् बुध धातोः लुट् प्रथम पुरुष एकवचने बुद्ध प्लस तास् प्लस डा. अत्रापि बोध प्लस ता इति स्थिते तकारस्य धकारः बोध प्लस धा जलां जस् झसि प्रथम धकारस्य धकारः बोधा. तुमुन् प्रत्यये बोद्धुम् तव्यत् प्रत्यये बोद्धव्यम्. So with this we will stop this lesson with Shanti mantra. ओम सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै. ओम शांति शांति शांति.